श्री विष्णु स्तोत्र। ॐ नमो वासुदेवाय नमः संकर्षणाय च प्रद्युम्नाय निरुद्धाय नमो नारायणाय च नमोऽस्तु बहुरूपाय विश्वरूपाय वेधसे निर्गुणायात्प्रयक्कर्याय शुचये शुक्लकर्मणे। ॐ नमः पद्मनाभाय पद्मगर्भोद्भवाय च नमोऽस्तु पद्मवर्णाय पद्महस्ताय ते नमः। ॐ नमः पुष्कराक्षाय सहस्राक्षाय मीढुषे नमः सहस्रपादाय सहस्रभुजमन्यवे। ॐ नमोऽस्तु वराहाय वरदाय सुमेधसे वरिष्ठाय वरेण्याय शरण्यायाच्युताय च। ॐ नमो बालरूपाय बालपद्मप्रभाय च बालार्कसोमनेत्राय मुञ्जकेशाय धीमते केशवाय नमो नित्यं नमो नारायणाय च माधवाय वरिष्ठाय गोविन्दाय नमो नमः। ॐ नमो विष्णवे नित्यं देवाय वसुरेतसे मधुसूदनाय नमः शुद्धायांशुधराय च नमोऽनन्ताय सूक्ष्माय नमः श्रीवत्सलधारिणे त्रिविक्रमाय च नमो दिव्य पीताम्बराय च सृष्टिकर्त्रे नमस्तुभ्यं गोप्त्रे धात्रे नमो नमः। नमोऽस्तु गुणभूताय निर्गुणाय नमो नमः। नमो वामनरूपाय नमो वामनकर्मणे नमो वामननेत्राय नमो वामनवाहिने नमो रम्याय पूज्याय नमस्त्वव्यक्तरूपिणे अप्रतर्क्याय शुद्धाय नमो भयहराय च संसारार्णव प्रोताय प्रशान्ताय स्वरूपिणे शिवाय सौम्यरूपाय रुद्रायोत्तारणाय च भवभङ्कृते चैव भवभोगप्रदाय च भवसङ्गातरूपाय भवसृष्टिकृते नमः। ॐ नमो दिव्यरूपाय सोमाग्निष्वतिसदाय च सोमसूर्यांशुकेशाय गोब्राह्मणहिताय च। ॐ नमो ऋक्ष्वरूपाय पदक्रमस्वरूपिणे ऋक्सुताय नमस्तुभ्यं नमो ऋक्सधनाय च। ॐ नमो यजुषां धात्रे यजुरूपाधराय च यजुर्याज्याय जुष्टाय यजुषां पतये नमः। ॐ नमः श्रीपते देव श्रीधराय वराय च श्रियः कान्ताय दान्ताय योगिचिन्त्याय योगिने। ॐ नमः सामरूपाय सामध्वनिवराय च। ॐ नमः सोम सौम्याय सामयोगविदे नमः। साम्ने च सामगीताय ॐ नमः सामधारिणे सामयज्ञविदे चैव नमः सामकराय च। नमस्त्वथर्षिरषे नमोऽथर्वस्वरूपिणे नमोस्त्वर्थपादाय नमोऽथर्वकराय च। ॐ नमो वज्रशीर्षाय मधुकैटभघातिने महोदधिजलस्थाय वेदाहरणकारिणे नमो दीप्तस्वरूपाय हृषिकेशाय वै नमः। नमो भगवते तुभ्यं वासुदेवाय ते नमः। नारायण नमस्तुभ्यं नमो लोकहिताय च। ॐ नमो मोहनाशाय भवभङ्कराय च गतिप्रदाय च नमो नमो बन्धहराय च त्रिलोक्यतेजसां कर्त्रे नमस्तेजः स्वरूपिणे योगेश्वराय शुद्धाय रामायोत्तरणाय च सुखाय सुखनेत्राय नमः सुकृतधारिणे वासुदेवाय वन्द्याय वामदेवाय वै नमः। देहिनां देहकर्त्रे च भेदभङ्कराय च देवैर्वान्दितदेहाय नमस्ते दिव्यमौलिने नमो वासनिवासाय वासव्यवहराय च। ॐ नमो वसुकर्त्रे च वसुवासप्रदाय च नमो यज्ञस्वरूपाय यज्ञेशाय च योगिने यतियोगकरेशाय नमो यज्ञाङ्गधारिणे संकर्षणाय च नमः प्रलम्बमथनाय च मेघघोषवत्नोत्तीर्ण वेगलाङ्गलधारिणे नमोऽस्तु ज्ञानिनां ज्ञान नारायणपरायण नमस्ते त्वामृते बन्धुर्नरोकोत्तरणे प्रभो अतस्त्वां सर्वभावेन प्रणतो न तत्सल मलमयत्कायजं वापि मानसमचैव केशव न तस्यान्त्योऽस्ति देवेश शालकस्त्वामृतेच्युत संसर्गाणि समस्तानि विहाय त्वामुपस्थितः संघो मेस्तु त्वया सार्धमात्मलायाभाय केशव कष्टमापस्तुष्पारं संसारवेद्मि केशव तापत्तय परिकृष्टस्तेन स्वां शरणं गतः एषणाभिर्जगत्सर्वं मोहितं मायया तव आकर्षितं च लोभाद्यैरतस्त्वामहस्माश्रितः नास्ति किञ्चित् सुखं विष्णो संसारस्थस्य देहिनः यथा यथा हि यज्ञेश त्वयि चित्ते प्रवर्तते तथा फलविहीनं तु सुखमात्यन्तिकं लभेत् नष्टो विवेकशून्योऽस्मि दृश्यते जगदातुरम् गोविन्दत्राहि संसारान् मुमुद्धर्तं त्वमर्हसि मग्नस्य मोहसलिले निरुत्तारे भवार्णवे। उद्धर्ता पुण्डरीकाक्ष त्वामृतन्यो न विद्यते। श्रीनारायण स्तोत्रम्। नमोऽनन्तस्वरूपाय नमो धर्मधराय च नमः स्थूलस्वरूपाय नमः सूक्ष्मस्वरूपिणे नमोऽन्वयस्वरूपाय सर्वान्तर्यामिणे नमः। नमोऽक्षरस्वरूपाय नमो मुक्तात्मकायते नमो व्यूहस्वरूपाय नमः कालस्वरूपिणे नमः कृष्णादिरूपाय नमो हिरण्मयाय च नमो वैराजरूपाय नमो गोलोकवासिने नमो वैकुण्ठवासाय नमो व्यासकृतावर्तिने नमो देवाय शान्ताय सूक्ष्मतत्त्वान्तरात्मने नमः कार्यस्वरूपाय नमः कारणरूपिणे नमो नारीस्वरूपाय नमो बीजप्रदायिने नमः पृथुस्वरूपाय नमः सलिलशायिने नमो ज्ञर्कस्वरूपाय नमो यज्ञमयाय च कृपां कुरु कृपानाथ जलात् सौल्यं विभावय। श्रीहरिस्तोत्रम्। नमस्ते जगद्व्यक्तरूप कारण कारण प्रधान पुरुषातीत स्थित्युत्पत्तिलयात्मक जगन्नियोजन पर स्वाहा भोगधरोत्तम जगदानन्दनन्दात्मन भगवन जगदीश्वर नियोजको नियोज्यश्च बिभ्राजन विष्णुरव्ययः नमस्तुभ्यं जगद्धातस्त्रिलोकालय विश्वकृत यः पालयति नित्यानि स्थापयत्येव तत्परः तम त्वां नियमरूपेण नमामि जगदीश्वर। त्वं माधवः प्रवेशकश्च कामः कामालयो लयः प्रसूतिच्युतिहेत्वर्थ त्राणकारणमीश्वरः न यस्य ते क्लेदाय स्युरापो नेष्मा यथोष्मणे न शीताय भवेच्छीतं तस्मै तुभ्यं नमो नमः। न समुद्रः प्लवकरो न शोषाय दहात्मकः न मृत्यवे यस्य यमस्तस्मै तुभ्यं नमो नमः। यच्चिद्धार्थं योगिभिः शान्तदेहे ऋणमार्गाणां यात्यरिद्धेय कृत्यं नित्यं यत्तद्रूपमार्गावस्तक्तं सत्त्वं त्राहित्राणमिच्छन् धरित्रीम्। ॐ नमो वासुदेवाय नमः सङ्कर्षणाय च प्रद्युम्नाय निरुद्धाय नमो नारायणाय च नमोऽस्तु बहुरूपाय विश्वरूपाय वेधसे निर्गुणायात्रयक्कर्याय शुचये शुक्लकर्मणे। ॐ नमः पद्मनाभाय पद्मगर्भोद्भवाय च नमोऽस्तु पद्मवर्णाय पद्महस्ताय ते नमः। ॐ नमः पुष्कराक्षाय सहस्राक्षाय मीढुसे नमः सहस्रपादाय सहस्रभुजमन्यवे। ॐ नमोऽस्तु वराहाय वरदाय सुमेधसे वरिष्ठाय वरेण्याय शरण्यायाच्युताय च। ॐ नमो बालरूपाय बालपद्मप्रभाय च बालार्कसोमनेत्राय मुञ्जकेशाय धीमते केशवाय नमो नित्यं नमो नारायणाय च माधवाय वरिष्ठाय गोविन्दाय नमो नमः। ॐ नमो विष्णवे नित्यं देवाय वसुरेतसे मधुसूदनाय नमः शुद्धायांशुधराय च नमोऽनन्ताय सूक्ष्माय नमः श्रीवत्सलधारिणे त्रिविक्रमाय च नमो दिव्य पीताम्बराय च सृष्टिकर्त्रे नमस्तुभ्यं गोप्त्रे धात्रे नमो नमः। नमोऽस्तु गुणभूताय निर्गुणाय नमो नमः। नमो वामनरूपाय नमो वामनकर्मणे नमो वामननेत्राय नमो वामनवाहिने नमो रम्याय पूज्याय नमस्त्वव्यक्तरूपिणे अप्रतर्क्याय शुद्धाय नमो भयहराय च संसारार्णव प्रोताय प्रशान्ताय स्वरूपिणे शिवाय सौम्यरूपाय रुद्रायोत्तारणाय च भवभङ्कृते चैव भवभोगप्रदाय च भवसङ्गातरूपाय भवसृष्टिकृते नमः। ॐ नमो दिव्यरूपाय सोमाग्निष्वतिसदाय च सोमसूर्यांशुकेशाय गोब्राह्मणहिताय च। ॐ नमो ऋक्ष्वरूपाय पदक्रमस्वरूपिणे ऋक्सुताय नमस्तुभ्यं नमो ऋक्सधनाय च। ॐ नमो यजुषां धात्रे यजुरूपाधराय च यजुर्याज्याय जुष्टाय यजुषां पतये नमः। ॐ नमः श्रीपते देव श्रीधराय वराय च श्रियः कान्ताय दान्ताय योगिचिन्त्याय योगिने। ॐ नमः सामरूपाय सामध्वनिवराय च। ॐ नमः सोमसौम्याय सामयोगविदे नमः। साम्ने च सामगीताय ॐ नमः सामधारिणे सामयज्ञविदे चैव नमः सामकराय च। नमस्त्वथर्षिरषे नमोऽथर्वस्वरूपिणे नमोस्त्वर्थपादाय नमोऽथर्वकराय च। ॐ नमो वज्रशीर्षाय मधुकैटवघातिने। महोदधिजलस्थाय वेदाहरणकारिणे नमो दीप्तस्वरूपाय हृषिकेशाय वै नमः। नमो भगवते तुभ्यं वासुदेवाय ते नमः। नारायण नमस्तुभ्यं नमो लोकहिताय च। ॐ नमो मोहनाशाय भवभङ्कराय च गतिप्रदाय च नमो नमो बन्धहराय च त्रिलोक्यतेजसां कर्त्रे नमस्तेजः स्वरूपिणे। योगेश्वराय शुद्धाय रामायोत्तरणाय च सुखाय सुखनेत्राय नमः सुकृतधारिणे। वासुदेवाय वन्द्याय वामदेवाय वै नमः। देहिनां देहकर्त्रे च भेदभङ्कराय च देवैर्वान्दितदेहाय नमस्ते दिव्यमौलिने। नमो वासनिवासाय वासव्यवहराय च। ॐ नमो वसुकर्त्रे च वसुवासप्रदाय च नमो यज्ञस्वरूपाय यज्ञेशाय च योगिने। यतियोगकरेशाय नमो यज्ञाङ्गधारिणे। संकर्षणाय च नमः प्रलम्बमथनाय च मेघघोषवत्नोत्तीर्ण वेगलाङ्गलधारिणे नमोऽस्तु ज्ञानिनां ज्ञान नारायणपरायण। नमस्ते त्वामृते बन्धुर्नरोकोत्तरणे प्रभो अतस्त्वां सर्वभावेन प्रणतो न तत्सल। मलमयतकायजमुवापि मानसमचैव केशव न तस्यान्त्योऽस्ति देवेश शालकस्त्वामृतेच्युत। संसर्गाणि समस्तानि विहाय त्वामुपस्थितः सङ्घो मेस्तु त्वया सार्धमात्मलायाभाय केशव। कष्टमापस्तुष्पारं संसारवेद्मि केशव तापत्तय परिकृष्टस्तेन स्वां शरणं गतः। एषणाभिर्जगत्सर्वं मोहितं मायया तव आकर्षितं च लोभाद्यैरतस्त्वामहस्माश्रितः। नास्ति किञ्चित् सुखं विष्णो संसारस्थस्य देहिनः यथा यथा हि यज्ञेश त्वयि चित्ते प्रवर्तते तथा फलविहीनं तो सुखमात्यन्तिकं लभेत्। नष्टो विवेकशून्योऽस्मि दृश्यते जगदातुरं गोविन्दत्राहि संसारान् मुमुद्धर्तं त्वमर्हसि। मग्नस्य मोहसलिले निरुत्तारे भवार्णवे उद्धर्ता पुण्डरीकाक्ष्य त्वामृतन्यो न विद्यते। श्रीनारायणस्तोत्रम्। नमोऽनन्तस्वरूपाय नमो धर्मधराय च नमः स्थूलस्वरूपाय नमः सूक्ष्मस्वरूपिणे नमोऽन्वयस्वरूपाय सर्वान्तर्यामिणे नमः। नमोऽक्षरस्वरूपाय नमो मुक्तात्मकायते नमो व्यूहस्वरूपाय नमः कालस्वरूपिणे नमः कृष्णादिरूपाय नमो हिरण्मयाय च नमो वैराजरूपाय नमो गोलोकवासिने नमो वैकुण्ठवासाय नमो व्यासकृतावर्तिने नमो देवाय शान्ताय सूक्ष्मतत्त्वान्तरात्मने नमः कार्यस्वरूपाय नमः कारणरूपिणे नमो नारीस्वरूपाय नमो बीजप्रदायिने नमः पृथुस्वरूपाय नमः सलिलशायिने नमो ज्ञर्कस्वरूपाय नमो यज्ञमयाय च कृपां कुरु कृपानाथ जलात्सौल्यं विभावय। श्रीहरिस्तोत्रम्। नमस्ते जगद्व्यक्तरूप कारणकारण प्रधानपुरुषातीत स्थित्युत्पत्तिलयात्मक जगन्नियोजन पर स्वाहा भोगधरोत्तम जगदानन्दनन्दात्मन भगवन् जगदीश्वर नियोजको नियोज्यश्च बिभ्राजन विष्णुरव्ययः। नमस्तुभ्यं जगद्धातस्त्रिलोकालय विश्वकृत यः पालयति नित्यानि स्थापयत्येव तत्परः तम त्वां नियमरूपेण नमामि जगदीश्वर। त्वं माधवः प्रवेशकश्च कामः कामालयो लयः प्रसूतिच्युतिहेत्वर्थ त्राणकारणमीश्वरः। न यस्य ते क्लेदाय स्युरापो नेष्मा यथोष्मणे न शीताय भवेच्छीतं तस्मै तुभ्यं नमो नमः। न समुद्रः प्लवकरो न शोषाय दहात्मकः न मृत्यवे यस्य यमस्तस्मै तुभ्यं नमो नमः। यच्चिद्धार्थं योगिभिः ऋणमार्गाणां यात्यरिद्धेय कृत्यं नित्यं यत्तद्रूपमार्गावस्तक्तं सत्त्वं त्राहित्राणमिच्छन् धरित्रीम्। ॐ नमो वासुदेवाय नमः संकर्षणाय च प्रद्युम्नाय निरुद्धाय नमो नारायणाय च नमोऽस्तु बहुरूपाय विश्वरूपाय वेधसे निर्गुणायात्रयक्कर्याय शुचये शुक्लकर्मणे। ॐ नमः पद्मनाभाय पद्मगर्भोद्भवाय च नमोऽस्तु पद्मवर्णाय पद्महस्ताय ते नमः। ॐ नमः पुष्कराक्षाय सहस्राक्षाय मीढुसे। नमः सहस्रपादाय सहस्रभुजमन्यवे। ॐ नमोऽस्तु वराहाय वरदाय सुमेधसे वरिष्ठाय वरेण्याय शरण्यायाच्युताय च। ॐ नमो बालरूपाय बालपद्मप्रभाय च बालार्कसोमनेत्राय मुञ्जकेशाय धीमते। केशवाय नमो नित्यं नमो नारायणाय च माधवाय वरिष्ठाय गोविन्दाय नमो नमः। ॐ नमो विष्णवे नित्यं देवाय वसुरेतसे मधुसूदनाय नमः शुद्धायांशुधराय च नमोऽनन्ताय सूक्ष्माय नमः श्रीवत्सलधारिणे त्रिविक्रमाय च नमो दिव्य पीताम्बराय च सृष्टिकर्त्रे नमस्तुभ्यं गोप्त्रे धात्रे नमो नमः। नमोऽस्तु गुणभूताय निर्गुणाय नमो नमः। नमो वामनरूपाय नमो वामनकर्मणे नमो वामननेत्राय नमो वामनवाहिने नमो रम्याय पूज्याय नमस्त्वव्यक्तरूपिणे अप्रतर्क्याय शुद्धाय नमो भयहराय च संसारार्णव प्रोताय प्रशान्ताय स्वरूपिणे शिवाय सौम्यरूपाय रुद्रायोत्तारणाय च भवभङ्कृते चैव भवभोगप्रदाय च भवसङ्गातरूपाय भवसृष्टिकृते नमः। ॐ नमो दिव्यरूपाय सोमाग्निष्वतिसदाय च सोमसूर्यांशुकेशाय गोब्राह्मणहिताय च। ॐ नमो ऋक्ष्वरूपाय पदक्रमस्वरूपिणे ऋक्सुताय नमस्तुभ्यं नमो ऋक्सधनाय च। ॐ नमो यजुषां धात्रे यजुरूपाधराय च यजुर्याज्याय जुष्टाय यजुषां पतये नमः। ॐ नमः श्रीपते देव श्रीधराय वराय च श्रियः कान्ताय दान्ताय योगिचिन्त्याय योगिने। ॐ नमः सामरूपाय सामध्वनिवराय च। ॐ नमः सोमसौम्याय सामयोगविदे नमः। साम्ने च सामगीताय ॐ नमः सामधारिणे सामयज्ञविदे चैव नमः सामकराय च। नमस्त्वथर्षिरषे नमोऽथर्वस्वरूपिणे नमोस्त्वर्थपादाय नमोऽथर्वकराय च। ॐ नमो वज्रशीर्षाय मधुकैटभघातिने महोदधिजलस्थाय वेदाहरणकारिणे नमो दीप्तस्वरूपाय हृषिकेशाय वै नमः। नमो भगवते तुभ्यं वासुदेवाय ते नमः। नारायण नमस्तुभ्यं नमो लोकहिताय च। ॐ नमो मोहनाशाय भवभङ्कराय च गतिप्रदाय च नमो नमो बन्धहराय च त्रिलोक्यतेजसां कर्त्रे नमस्तेजः स्वरूपिणे योगेश्वराय शुद्धाय रामायोत्तरणाय च सुखाय सुखनेत्राय नमः सुकृतधारिणे वासुदेवाय वन्द्याय वामदेवाय वै नमः। देहिनां देहकर्त्रे च भेदभङ्ककराय च देवैर्वान्दितदेहाय नमस्ते दिव्यमौलिने नमो वासनिवासाय वासव्यवहराय च। ॐ नमो वसुकर्त्रे च वसुवासप्रदाय च नमो यज्ञस्वरूपाय यज्ञेशाय च योगिने यतियोगकरेशाय नमो यज्ञाङ्गधारिणे संकर्षणाय च नमः प्रलम्बमथनाय च मेघघोषवत्नोत्तीर्ण वेगलाङ्गलधारिणे नमोऽस्तु ज्ञानिनां ज्ञान नारायणपरायण नमस्ते त्वामृते बन्धुर्नरोकोत्तरणे प्रभो अतस्त्वां सर्वभावेन प्रणतो न तत्सल मलमयतकायजं वापि मानसमचैव केशव न तस्यान्त्योऽस्ति देवेश शालकस्त्वामृतेच्युत संसर्गाणि समस्तानि विहाय त्वामुपस्थितः संघो मेस्तु त्वया सार्धमात्मलायाभाय केशव कष्टमापस्तुष्पारं संसारवेद्मि केशव तापत्तय परिकृष्टस्तेन स्वां शरणं गतः एषणाभिर्जगत्सर्वं मोहितं मायया तव आकर्षितं च लोभाद्यैरतस्त्वामहस्माश्रितः नास्ति किञ्चित् सुखं विष्णो संसारस्थस्य देहिनः यथा यथा हि यज्ञेश त्वयि चित्ते प्रवर्तते तथा फलविहीनं तो सुखमात्यन्तिकं लभेत् नष्टो विवेकशून्योऽस्मि दृश्यते जगदातुरम् गोविन्दत्राहि संसारान् मुमुद्धर्तं त्वमर्हसि मग्नस्य मोहसलिले निरुत्तारे भवार्णवे उद्धर्ता पुण्डरीकाक्ष्य त्वामृतन्यो न विद्यते। श्रीनारायणस्तोत्रम्। नमोऽनन्तस्वरूपाय नमो धर्मधराय च नमः स्थूलस्वरूपाय नमः सूक्ष्मस्वरूपिणे नमोऽन्वयस्वरूपाय सर्वान्तर्यामिणे नमः नमोऽक्षरस्वरूपाय नमो मुक्तात्मकायते नमो व्यूहस्वरूपाय नमः कालस्वरूपिणे नमः कृष्णादिरूपाय नमो हिरण्मयाय च। नमो वैराजरूपाय नमो गोलोकवासिने नमो वैकुण्ठवासाय नमो व्यासकृतावर्तिने नमो देवाय शान्ताय सूक्ष्मतत्त्वान्तरात्मने नमः कार्यस्वरूपाय नमः कारणरूपिणे नमो नारीस्वरूपाय नमो बीजप्रदायिने नमः पृथुस्वरूपाय नमः सलिलशायिने नमो ज्ञर्कस्वरूपाय नमो यज्ञमयाय च कृपां कुरु कृपानाथ जलात्सौल्यं विभावय। श्रीहरिस्तोत्र। नमस्ते जगद्व्यक्तरूप कारण कारण प्रधान पुरुषातीत स्थित्युत्पत्तिलयात्मक जगन्नियोजन पर स्वाहा भोगधरोत्तम जगदानंदनंदात्मन भगवन जगदीश्वर नियोजको नियोज्यश्च बिभ्राजन विष्णुरव्ययः नमस्तुभ्यं जगद्धातस्त्रिलोकालय विश्वकृत यः पालयति नित्यानि स्थापयत्येव तत्परः तम त्वां नियमरूपेण नमामि जगदीश्वर। त्वं माधवः प्रवेशकश्च कामः कामालयो लयः प्रसूतिच्युतिहेत्वर्थ त्राणकारणमीश्वरः न यस्य ते क्लेदाय स्युरापो नेष्मा यथोष्मणे न शीताय भवेच्छीतं तस्मै तुभ्यं नमो नमः। न समुद्रः प्लवकरो न शोषाय दहात्मकः न मृत्यवे यस्य यमस्तस्मै तुभ्यं नमो नमः। यच्चिद्धार्थं योगिभिः शान्तदेहे ऋणमार्गाणां यात्यरिध्येयकृत्यं नित्यं यत्तद्रूपमार्गावस्तक्तं सत्त्वं त्राहित्राणमिच्छन् धरित्रीम्। ॐ नमो वासुदेवाय नमः संकर्षणाय च प्रद्युम्नाय निरुद्धाय नमो नारायणाय च नमोऽस्तु बहुरूपाय विश्वरूपाय वेधसे निर्गुणायात्रयक्कर्याय शुचये शुक्लकर्मणे। ॐ नमः पद्मनाभाय पद्मगर्भोद्भवाय च नमोऽस्तु पद्मवर्णाय पद्महस्ताय ते नमः। ॐ नमः पुष्कराक्षाय सहस्राक्षाय मीढुसे नमः सहस्रपादाय सहस्रभुजमन्यवे। ॐ नमोऽस्तु वराहाय वरदाय सुमेधसे वरिष्ठाय वरेण्याय शरण्यायाच्युताय च। ॐ नमो बालरूपाय बालपद्मप्रभाय च बालार्कसोमनेत्राय मुञ्जकेशाय धीमते केशवाय नमो नित्यं नमो नारायणाय च माधवाय वरिष्ठाय गोविन्दाय नमो नमः। ॐ नमो विष्णवे नित्यं देवाय वसुरेतसे मधुसूदनाय नमः शुद्धायांशुधराय च नमोऽनन्ताय सूक्ष्माय नमः श्रीवत्सलधारिणे त्रिविक्रमाय च नमो दिव्य पीताम्बराय च सृष्टिकर्त्रे नमस्तुभ्यं गोप्त्रे धात्रे नमो नमः। नमोऽस्तु गुणभूताय निर्गुणाय नमो नमः। नमो वामनरूपाय नमो वामनकर्मणे नमो वामननेत्राय नमो वामनवाहिने नमो रम्याय पूज्याय नमस्त्वव्यक्तरूपिणे अप्रतर्क्याय शुद्धाय नमो भयहराय च संसारार्णव प्रोताय प्रशान्ताय स्वरूपिणे शिवाय सौम्यरूपाय रुद्रायोत्तारणाय च भवभङ्कृते चैव भवभोगप्रदाय च भवसङ्गातरूपाय भवसृष्टिकृते नमः। ॐ नमो दिव्यरूपाय सोमाग्निष्वतिसदाय च सोमसूर्यांशुकेशाय गोब्राह्मणहिताय च। ॐ नमो ऋक्ष्वरूपाय पदक्रमस्वरूपिणे ऋक्सुताय नमस्तुभ्यं नमो ऋक्सधनाय च। ॐ नमो यजुषां धात्रे यजुरूपाधराय च यजुर्याज्याय जुष्टाय यजुषां पतये नमः। ॐ नमः श्रीपते देव श्रीधराय वराय च श्रियः कान्ताय दान्ताय योगिचिन्त्याय योगिने। ॐ नमः सामरूपाय सामध्वनिवराय च। ॐ नमः सोम सौम्याय सामयोगविदे नमः। साम्ने च सामगीताय ॐ नमः सामधारिणे सामयज्ञविदे चैव नमः सामकराय च। नमस्त्वथर्षिरषे नमोऽथर्वस्वरूपिणे नमोस्त्वर्थपादाय नमोऽथर्वकराय च। ॐ नमो वज्रशीर्षाय मधुकैटभघातिने महोदधिजलस्थाय वेदाहरणकारिणे नमो दीप्तस्वरूपाय हृषिकेशाय वै नमः। नमो भगवते तुभ्यं वासुदेवाय ते नमः। नारायण नमस्तुभ्यं नमो लोकहिताय च। ॐ नमो मोहनाशाय भवभङ्कराय च गतिप्रदाय च नमो नमो बन्धहराय च। त्रिलोक्यतेजसां कर्त्रे नमस्तेजः स्वरूपिणे। योगेश्वराय शुद्धाय रामायोत्तरणाय च सुखाय सुखनेत्राय नमः सुकृतधारिणे। वासुदेवाय वन्द्याय वामदेवाय वै नमः। देहिनां देहकर्त्रे च भेदभङ्ककराय च देवैर्वान्दितदेहाय नमस्ते दिव्यमौलिने। नमो वासनिवासाय वासव्यवहराय च ॐ नमो वसुकर्त्रे च वसुवासप्रदाय च नमो यज्ञस्वरूपाय यज्ञेशाय च योगिने। यतियोगकरेशाय नमो यज्ञाङ्गधारिणे। संकर्षणाय च नमः प्रलम्बमथनाय च मेघघोषोत्तीर्ण वेगलाङ्गलधारिणे। नमोऽस्तु ज्ञानिनां ज्ञान नारायणपरायण। नमेस्ते त्वामृते बन्धुर्नरोकोत्तरणे प्रभो। अतस्त्वां सर्वभावेन प्रणतो न तत्सल। मलमयतकायजमुवापि मानसमचैव केशव। न तस्यान्त्योऽस्ति देवेश शालकस्त्वामृतेच्युत। संसर्गाणि समस्तानि विहाय त्वामुपस्थितः। संघो मेस्तु त्वया सार्धमात्मलायाभाय केशव। कष्टमापस्तुष्पारं संसार वेद्मि केशव। तापत्तय परिकृष्टस्तेन स्वां शरणं गतः। एषणाभिर्जगत्सर्वं मोहितं मायया तव। आकर्षितं च लोभाद्यैरतस्त्वामहस्माश्रितः। नास्ति किञ्चित् सुखं विष्णो संसारस्थस्य देहिनः। यथा यथा हि यज्ञेश त्वयि चित्ते प्रवर्तते तथा फलविहीनं तु सुखमात्यन्तिकं लभेत्। नष्टो विवेकशून्योऽस्मि दृश्यते जगदातुरम्। गोविन्दत्राहि संसारान् मुमुद्धर्तुं त्वमर्हसि। मग्नस्य मोहसलिले निरुत्तारे भवार्णवे। उद्धर्ता पुण्डरीकाक्ष त्वामृतन्यो न विद्यते। श्रीनारायणस्तोत्रम्। नमोऽनन्तस्वरूपाय नमो धर्मधराय च नमः स्थूलस्वरूपाय नमः सूक्ष्मस्वरूपिणे। नमोऽन्वयस्वरूपाय सर्वान्तर्यामिणे नमः। नमोऽक्षरस्वरूपाय नमो मुक्तात्मकायते। नमो व्यूहस्वरूपाय नमः कालस्वरूपिणे। नमः कृष्णादिरूपाय नमो हिरण्मयाय च। नमो वैराजरूपाय नमो गोलोकवासिने। नमो वैकुण्ठवासाय नमो व्यासकृतावर्तिने। नमो देवाय शान्ताय सूक्ष्मतत्त्वान्तरात्मने। नमः कार्यस्वरूपाय नमः कारणरूपिणे। नमो नारीस्वरूपाय नमो बीजप्रदायिने। नमः पृथुस्वरूपाय नमः सलिलशायिने। नमो ज्ञर्कस्वरूपाय नमो यज्ञमयाय च। कृपां कुरु कृपानाथ जलात्सौल्यं विभावय। श्रीहरिस्तोत्रम्। नमस्ते जगद्व्यक्तरूप कारणकारण प्रधानपुरुषातीत स्थित्युत्पत्तिलयात्मक जगन्नियोजन पर स्वाहा भोगधरोत्तम जगदानन्दनन्दात्मन भगवन जगदीश्वर। नियोजको नियोज्यश्च बिभ्राजन विष्णुरव्ययः। नमस्तुभ्यं जगद्धातस्त्रिलोकालय विश्वकृत। यः पालयति नित्यानि स्थापयत्येव तत्परः। तम त्वां नियमरूपेण नमामि जगदीश्वर। त्वं माधवः प्रवेशकश्च कामः कामालयो लयः। प्रसूतिच्युतिहेत्वर्थ त्राणकारणमीश्वरः। न यस्य ते क्लेदाय स्युरापो नेष्मा यथोष्मणे। न शीताय भवेच्छीतं तस्मै तुभ्यं नमो नमः। न समुद्रः प्लवकरो न शोषाय दहात्मकः। न मृत्यवे यस्य यमस्तस्मै तुभ्यं नमो नमः। यच्चिद्धार्थं योगिभिः ऋणमार्गाणां यात्यरिध्येय कृत्यं। नित्यं यत्तद्रूपमार्गावस्तक्तं सत्त्वं त्राहित्राणमिच्छन् धरित्रीम्। ॐ नमो वासुदेवाय नमः संकर्षणाय च प्रद्युम्नाय निरुद्धाय नमो नारायणाय च। नमोऽस्तु बहुरूपाय विश्वरूपाय वेधसे। निर्गुणायात्रयक्कर्याय शुचये शुक्लकर्मणे। ॐ नमः पद्मनाभाय पद्मगर्भोद्भवाय च। नमोऽस्तु पद्मवर्णाय पद्महस्ताय ते नमः। ॐ नमः पुष्कराक्षाय सहस्राक्षाय मीढुसे। नमः सहस्रपादाय सहस्रभुजमन्यवे। ॐ नमोऽस्तु वराहाय वरदाय सुमेधसे। वरिष्ठाय वरेण्याय शरण्यायाच्युताय च। ॐ नमो बालरूपाय बालपद्मप्रभाय च। बालार्कसोमनेत्राय मुञ्जकेशाय धीमते। केशवाय नमो नित्यं नमो नारायणाय च। माधवाय वरिष्ठाय गोविन्दाय नमो नमः। ॐ नमो विष्णवे नित्यं देवाय वसुरेतसे। मधुसूदनाय नमः शुद्धायांशुधराय च। नमोऽनन्ताय सूक्ष्माय नमः श्रीवत्सलधारिणे। त्रिविक्रमाय च नमो दिव्य पीताम्बराय च। सृष्टिकर्त्रे नमस्तुभ्यं गोप्त्रे धात्रे नमो नमः। नमोऽस्तु गुणभूताय निर्गुणाय नमो नमः। नमो वामनरूपाय नमो वामनकर्मणे। नमो वामननेत्राय नमो वामनवाहिने। नमो रम्याय पूज्याय नमस्त्वव्यक्तरूपिणे। अप्रतर्क्याय शुद्धाय नमो भयहराय च। संसारार्णव प्रोताय प्रशान्ताय स्वरूपिणे। शिवाय सौम्यरूपाय रुद्रायोत्तारणाय च। भवभङ्कृते चैव भवभोगप्रदाय च। भवसङ्गातरूपाय भवसृष्टिकृते नमः। ॐ नमो दिव्यरूपाय सोमाग्निष्वतिसदाय च। सोमसूर्यांशुकेशाय गोब्राह्मणहिताय च। ॐ नमो ऋक्ष्वरूपाय पदक्रमस्वरूपिणे। ऋक्सुताय नमस्तुभ्यं नमो ऋक्सधनाय च। ॐ नमो यजुषां धात्रे यजुरूपाधराय च। यजुर्याज्याय जुष्टाय यजुषां पतये नमः। ॐ नमः श्रीपते देव श्रीधराय वराय च। श्रियः कान्ताय दान्ताय योगिचिन्त्याय योगिने। ॐ नमः सामरूपाय सामध्वनिवराय च। ॐ नमः सोमसौम्याय सामयोगविदे नमः। साम्ने च सामगीताय ॐ नमः सामधारिणे। सामयज्ञविदे चैव नमः सामकराय च। नमस्त्वथर्षिरषे नमोऽथर्वस्वरूपिणे। नमोस्त्वर्थपादाय नमोऽथर्वकराय च। ॐ नमो वज्रशीर्षाय मधुकैटभघातिने। महोदधिजलस्थाय वेदाहरणकारिणे। नमो दीप्तस्वरूपाय हृषिकेशाय वै नमः। नमो भगवते तुभ्यं वासुदेवाय ते नमः। नारायण नमस्तुभ्यं नमो लोकहिताय च। ॐ नमो मोहनाशाय भवभङ्कराय च। गतिप्रदाय च नमो नमो बन्धहराय च। त्रिलोक्यतेजसां कर्त्रे नमस्तेजः स्वरूपिणे। योगेश्वराय शुद्धाय रामायोत्तरणाय च। सुखाय सुखनेत्राय नमः सुकृतधारिणे। वासुदेवाय वन्द्याय वामदेवाय वै नमः। देहिनां देहकर्त्रे च भेदभङ्ककराय च। देवैर्वान्दितदेहाय नमस्ते दिव्यमौलिने। नमो वासनिवासाय वासव्यवहराय च। ॐ नमो वसुकर्त्रे च वसुवासप्रदाय च। नमो यज्ञस्वरूपाय यज्ञेशाय च योगिने। यतियोगकरेशाय नमो यज्ञाङ्गधारिणे। संकर्षणाय च नमः प्रलम्बमथनाय च। मेघघोषवत्नोत्तीर्ण वेगलाङ्गलधारिणे। नमोऽस्तु ज्ञानिनां ज्ञान नारायणपरायण। नमस्ते त्वामृते बन्धुर्नरोकोत्तरणे प्रभो। अतस्त्वां सर्वभावेन प्रणतो न तत्सल। मलमयतकायजं वापि मानसमचैव केशव। न तस्यान्त्योऽस्ति देवेश शालकस्त्वामृतेच्युत। संसर्गाणि समस्तानि विहाय त्वामुपस्थितः। सङ्घो मेऽस्तु त्वया सार्धमात्मलायाभाय केशव। कष्टमापस्तुष्पारं संसारवेद्मि केशव। तापत्तय परिकृष्टस्तेन स्वां शरणं गतः। एषणाभिर्जगत्सर्वं मोहितं मायया तव। आकर्षितं च लोभाद्यैरतस्त्वामहस्माश्रितः। नास्ति किञ्चित् सुखं विष्णो संसारस्थस्य देहिनः। यथा यथा हि यज्ञेश त्वयि चित्ते प्रवर्तते। तथा फलविहीनं तु सुखमात्यन्तिकं लभेत्। नष्टो विवेकशून्योऽस्मि दृश्यते जगदातुरम्। गोविन्दत्राहि संसारान् मुमुद्धर्तं त्वमर्हसि। मग्नस्य मोहसलिले निरुत्तारे भवार्णवे। उद्धर्ता पुण्डरीकाक्ष त्वामृतन्यो न विद्यते। श्रीनारायणस्तोत्रम्। नमोऽनन्तस्वरूपाय नमो धर्मधराय च। नमः स्थूलस्वरूपाय नमः सूक्ष्मस्वरूपिणे। नमोऽन्वयस्वरूपाय सर्वान्तर्यामिणे नमः। नमोऽक्षरस्वरूपाय नमो मुक्तात्मकायते। नमो व्यूहस्वरूपाय नमः कालस्वरूपिणे। नमः कृष्णादिरूपाय नमो हिरण्मयाय च। नमो वैराजरूपाय नमो गोलोकवासिने। नमो वैकुण्ठवासाय नमो व्यासकृतावर्तिने। नमो देवाय शान्ताय सूक्ष्मतत्त्वान्तरात्मने। नमः कार्यस्वरूपाय नमः कारणरूपिणे। नमो नारीस्वरूपाय नमो बीजप्रदायिने नमः पृथुस्वरूपाय नमः सलिलशायिने नमो ज्ञर्कस्वरूपाय नमो यज्ञमयाय च कृपां कुरु कृपानाथ जलात्सौल्यं विभावय। श्रीहरिस्तोत्रम्। नमस्ते जगद्व्यक्तरूप कारण कारण प्रधान पुरुषातीत स्थित्युत्पत्तिलयात्मक जगन्नियोजन पर स्वाहा भोगधरोत्तम जगदानंदनंदात्मन भगवन जगदीश्वर नियोजको नियोज्यश्च बिभ्राजन विष्णुरव्ययः नमस्तुभ्यं जगद्धातस्त्रिलोकालय विश्वकृत यः पालयति नित्यानि स्थापयत्येव तत्परः तम त्वां नियमरूपेण नमामि जगदीश्वर। त्वं माधवः प्रवेशकश्च कामः कामालयो लयः प्रसूतिच्युतिहेत्वर्थ त्राणकारणमीश्वरः न यस्य ते क्लेदाय स्युरापो नेष्मा यथोष्मणे न शीताय भवेच्छीतं तस्मै तुभ्यं नमो नमः। न समुद्रः प्लवकरो न शोषाय दहात्मकः न मृत्यवे यस्य यमस्तस्मै तुभ्यं नमो नमः। यच्चिद्धार्थं योगिभिः ऋणमार्गाणां यात्यरिद्धेय कृत्यं नित्यं यत्तद्रूपमार्गावस्तक्तं सत्त्वं त्राहित्राणमिच्छन् धरित्रीम्।